शुक्तं पंचदशं च श्रीकामः शतसंजमे पद्मालये पद्मधे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमधुरे तद्भावमयि सन्ति भवता पुत्रपौत्राधनं धान्यम् अभ्युगादिगवेदकं प्रजानां भवति माता आयुष्मन्तो परतमे धर्मगिरि धर्म वायु धर्म सूर्यो धर्म वसो धर्म इन्द्रो धर्मपतिर्वरं धर्मकृते वैनते सोमं पिब सोमं यन्मतः सोमं धनं सोमेनो मह्यं ददाति सोमिना नक्रोणो सर्वं नलो भोना सुभामदे भवन्ति पुण्यानां भक्तानां श्रीयुक्तं जगेन सरस्वतीजगे सरोजहस्ते नवलप्रकाशुपतङ्गवन्दशोभे भगवति हरिवल्लभे मनोहरे त्रिभुवनभूतिकरी प्रसिद्धमह्यं विष्णुभक्ते क्षमां देवी माधवी माधवप्रियं लक्ष्मीप्रियसखीं देवी नमामि चितवल्लभां महालक्ष्मी चलिमहे विष्णुपत्नी चलिमहि तन्नो लक्ष्मी प्रचोदयात् श्रीवत्ससमायुक्त महारुद्यमाशुभवतिं पशुभवपतलाभं शतसंवत्सरं दीर्घमायुरस्तु ओम नमस्कारे महात्मोपचारे संपूज्य श्रीयुक्त श्रीमहालक्ष्म्यार्पणमस्तु हरि ओम ओम हिरण्यवर्णां हरिं सुवर्णवदनां चन्द्रां हिरण्मयलक्ष्मीं नादवेदो मावा तामावरजातवेदो लक्ष्मीमर्पणामि यक्षां हिरण्यन्देयं गातश्वं पुरुषाणाम् अश्वपुरवासपथ्याम् अस्तिनाथप्रवर्तिं ब्रह्मदेवीं भव्ये श्रीरमादेवी युगदां काशोषितां हिरण्यप्राणानां मातरां जलन्तीं रक्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां ताभियोगव्येष्टम्मा चन्द्राप्रभासाय शिशाजन्तीं जल्लोके देवनिष्ठामनारां तां प्रतिनिमीशम् अहं प्रपद्ये लक्ष्मीं मेयन्ततां तामणे आदित्यवर्णे तपसोभिजातो वनस्पति समक्षोदविद्वा तस्य प्रधानकर्तानदन्तो मायान्तरायाः सभायाः लक्ष्मी उभयतुमां देवतः कीर्तिश्च परिणातः प्रादुर्भूतो भ्रातेष्टिं कीर्तिमध्यं ददामि शुक्तिपाकां वनां ज्येष्ठां महालक्ष्मी नाट्याम्यं तद्वेन प्रजाभूता मयि सम्भवतगमा ब्रह्माशय मेकुले मातरं पद्ममालिनीम् आपद्नानि चक्रीतावद्मे कहे विजयदेवी मातरं ब्रह्माशय मेकुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीम् चन्द्रां हिरण्मये लक्ष्मीं जातवेदो भावः तामावः जातवेदो लक्ष्मीमर्पणामि यस्यां हिरण्यं प्रभुतिं गावदास्योत्सवानि विद्येयं पुरुषाणां यत्कुचि प्रयतो भूत्वा जोहारदास्यं वस्त्रं ग्रहं शुक्तं पंचदशं च श्रीकामः शतसंजमे पद्मालये पद्मगे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमधुरे तद्भावमयि सन्ति भवता पुत्रपौत्राधनं धान्यम् अभ्युगादिगवेदकं प्रजानां भवति माता आयुष्मन्तो परतमे धर्मगिरि धर्म वायु धर्म सूर्यो धर्म वसो धर्म इन्द्रो धर्मपतिर्वरं धर्मस्तमे वैनते सोमं पिब सोमं योधमत्रः सोमं धरितु सोमिनो मह्यं ददाति सोमिना नक्रोणो सर्वं नलो भोगा सुभामतिं भवन्ति पुण्यानां भक्तानां श्रीयुक्तं जगेन सरस्वतीजगे सरोजहस्ते नवलप्रकाशुपतङ्गवन्दशोभे भगवति हरिवल्लभे मनोहरे त्रिभुवनभूतिकरी प्रसिद्धमह्यं विष्णुपत्नी क्षमां देवी माधवी माधवप्रियं लक्ष्मीप्रियसखीं देवी नमामि चितवल्लभां महालक्ष्मी चलिमहे विष्णुपत्नी चलिमहि तन्नो लक्ष्मी प्रचोदयात् श्रीवत्ससमायुक्त महारुद्यमाशुभवतिं वासुभवपतलाभं शतसंवत्सरं दीर्घमायुरस्तु ओम नमस्कारे महात्मोपचारे संपूज्य श्रीयुक्त श्रीमहालक्ष्म्यार्पणमस्तु అభిషేక సమయంలో గుడి మొగట వచ్చి నిలబడితే ఎనిక వాళ్ళకి దర్శనం కాదు అని నేను చాలాసార్లు చెప్పినాను. మనమే ఆలోచించాలి. మన తరపు నుంచి లేదో దర్శనం అవ్వట్లేదు వదిలేసి మీకు చెప్పడం జరిగింది. ఇంకా ఎవరికి అర్థం అవ్వట్లేదు నాకు అడగండి, నేను ఆ భాషలో చెప్తాను. సంతోషి